Bishak Varnanam 536 Krishanu Astu evam bhavatu iti anyato vikshya swapahasam anyataha drishtva mandahasena vadati kim upahasam karoti ityukte parikasam karoti ityartha kim parikasam karoti मित्योषधैर्गन्धमृषाकषायैः असह्यलेख्यैः भयतार्थतैलैः वैद्या इमे वञ्चितरुग्णवर्गाः पिचण्डभाण्डं परिपूरयन्ति स्वामी हन्त इत्युक्ते अभो क्रूरता अतीव दुःखकरं किम् इत्युक्ते वंचित रुग्णवर्गाः वयं सर्वे इमे वैद्याः किं कुर्वन्ति इत्युक्ते मिथ्यौषधैः नाम इदम् औषधं रोगं निवारयति वा न वा इति परीक्षां विना तत्र औषधं दास्यन्ति तमिळ् भाषायाम् उच्यते खलु 1000 पेर कोन्न अरवैद्यन् इति उच्यते अतः तद्वत् नित्यौषधैः अनन्तरं किं कुर्वन्ति मे वैद्याः मृषाकषायैः मृषाकषाय नाम कषायम् अपि पूर्ववत् वृथा प्रयोजनं विना एवम् असख्य लेख्यं नाम तत्र लेह्यम् इति उच्यते तद् एवम् अयथार्थतैलैः तैलं तावत् पिचण्डभाण्डं परिपूरयन्ति पिचण्डम् इत्युक्ते उदरम् इत्यर्थः स्व उदरं परिपूरयन्ति स्व उदरं परिपूरयन्ति किं कृत्वा मिथ्या औषधैः मृषाकषायैः असह्यलेख्यैः एतार्थतैलैः परिपूरयन्ति वञ्चितरुग्णवर्गाः स्वभान्ति अत्र अस्मिन् श्लोके कश्चन विशेषः सर्वाण्यपि पदानि प्रायेण तृतीया बहुवचनान्तं पदं वर्तते मिथ्यौषधैः हन्तमृषाकषायैः असख्यलेख्यैरयथार्थतैलैः वैद्या इमे वञ्चितरुग्णवर्गाः पिचण्डभाण्डं परिपूरयन्ति पिचण्डभाण्डम् इत्युक्ते उदरभाण्डम् उदरं परिपूरयन्ति मध्ये मध्ये न श्रूयते स्वामी वाक्यमस्ति तदा तद्वत् कुर्वन्ति इति अस्य श्लोकस्य अर्थः द्वितीयः किञ्च न धातोर्विज्ञानं न च परिचयो वैद्यकणये पेते वैद्या इति तरलयन्तो जडजनान् स्वामी मध्ये मध्ये न श्रूयते स्वामी मध्ये मध्ये न श्रूयते सुहरन्ते गदभुजां पश्यन्तु अयमपि श्लोकः वैद्यान् निन्दति कृष्ण किं त्रिधातुः वर्तते अस्माकं शरीरे वादं पित्तं कफम् इति अतः धातुविज्ञानं न जानाति न च वैद्यकणयः नाम वैद्यशास्त्रं चरकसंहिता सुश्रुतसंहिता आयुर्वेद इत्यादि ज्ञानं नास्ति धातुविज्ञानं न रोगति अस्तु अवगतिः अयं रोगः किं करोति
अनेन रोगेण किं भवति इत्यादि तत्त्व अवगतिरपि नास्ति वस्तुगुणदीः अपि न वस्तुनः नाम शैत्य उष्णादिगुणमपि न जानाति मन्दतायुक्तान् जनान् तरलयन्तः नाम किं कुर्वन्ति तान् सर्वान् मोहयन्ति मोहं कुर्वन्ति परिचयो नास्ति रोगाणां तत्त्वज्ञानं नास्ति वस्तुगुणानां ज्ञानमपि नास्ति तथापि जडजनान् मोहयन्ति एते वैद्याः अतः किं कर्तुं शक्यते इत्युक्ते मृत्योः भृत्याः इव मृत्युः नाम यमः यमस्य भृत्यः नाम कर्मकारी इव गदजुषां गदः इत्युक्ते व्याधिः इत्यर्थः गदजुषां रोगयुतानां वसुः असून् च हरन्ति वसु नाम द्रव्यम् असून् प्राणानपि हरन्ति इति मन्ये हास्यरसपूर्णम् अस्ति कथम् इत्युक्ते वैद्यराज नमस्तुभ्यं यमराज सहोदरं यमस्तु हरते प्राणान् वैद्यः प्राणान् धनानि च अतः वैद्यराज ये वैद्यराज डॉक्टर नमस्कार यमराज सहोदरन यमनुக்கு சகோதரன் யமனுக்கு உனக்கு என்ன வித்தியாசம் யமஸ்து ஹரதே பிராணான் யமன் வந்து வெறும் உயிரை தான் எடுக்கிறான் வைத்தியகா பிராணான் காசி பிடிங்கிட்டு रोगाणां तत्त्वज्ञानं नास्ति वस्तुगुणदीः अपि नास्ति तथापि जड मोहयन्ति जनान् अतः एते तावत् भृत्याः भवन्ति मृत्योः अतः श्लोकार्थ अवगतो वा मैडम अवगतं स्वामी मध्ये मध्ये न श्रूयते किञ्चित् इंटरनेट प्रॉब्लम किमपि कर्तुं शक्यं वा पुनः वदामि अपि च कषायैरुपवासैश्च नृणाम् उल्लाघतां कृतां निजौषधकृतां वैद्यो निवेद्य हरते धनम् पश्यन्तु कषायैः कषायं नाम कषायः तत्र वैद्यः ददाति एवम् उपवासैः तत्र एकः ग्रन्थः वर्तते सर्वस्य रोगस्य उत्तमम् औषधं किम् इत्युक्ते लङ्घनं परमौषधम् इत्युच्यते किमपि उदरवेदना अस्ति चेत् अयं किं कुर्मः रात्रौ उपवासं कुर्मः चेत् लङ्घनं भवति चेत् रोगः निवर्तते अतः कषायैः उपवासैः कृतां तृणां नाम कृतां कषायैः त्रिकटुकषायः त्रिफलकषायः इति उपवासै लङ्घनैः तृणां मनुष्याणाम् उल्लाघतां रोगं विना कृतां सम्पादितां निजौषधीकृतां निवेद्य स्वामी राजा वैद्यः किं करोति अद्य प्रतिदिनं किञ्चित् एकं इड्ली स्वीकरोतु किमपि यवागुं स्वीकरोतु कापि न एवं रूपेण सः अस्माकं कृते अस्माकं सविधे यदस्ति तदेव कथयति परन्तु तेन रोगः निवृत्तश्चेदपि सः किं करोति तेन कृत औषधेनैव निवृत्तम् इति सः किं करोति
वैद्यः धनं वदते अस्माकं धनं स्वीकरोति इदानीं तावत् अस्माकं मधुरान्तकनगरे तावत् पूर्वं तावत् डाक्टर् फीस् तावत् 20 रुपीस् इति आसीत् इदानीं 200 जाति अतः धनं वरते इति कषायैरुपवासैश्च तृणाम् उल्लखतां कृतां निजौषधकृतां वैद्यो निवेद्य हरते धनम् इति एतावत् पर्यन्तं वैद्यस्य विषये कृशाणुना दोषः आरोपितः इदानीं विश्वावसु वयस्य विश्वोपकारिषु वैद्येषु अवध्यानि न कलयेतः विशेष उपकारं ये कुर्वन्ति सर्वजन उपकारं ये कुर्वन्ति वैद्याः तेषां विषये दूषणं तावत् न मा कुर्वीत न करोतु इति वदति कथं मस्ते दुस्सहवेदना कबलिते मग्ने स्वरेन्दर्गलम् तप्तायां जरपावकेन च तनौ तान्ते कृषिकव्रते धूने बन्धुजने कृतप्रलभने धैर्यं विधातुं पुनः कस्सक्तः कलितामयप्रशमनात् वेद्यात् परो विद्यते आश्चर्यतमः इन्ट्रो मस्ते मस्ते नाम रोगिणः मस्ते शिरसि किं कुर्वन्ति दुस्सहवेदना कबलिते शिरोवेदना अस्ति अतीव शिरोवेदना अस्ति तर्हि वयं किं कुर्मः विक्स् आक्सन् 500 अथवा अमृताञ्जनम् इत्यादिकं वयं तद् अन्तर्गतं स्वरे मग्ने एवं भाषणं कर्तुं न शक्तः भवति स्फुटवक्ता वचनं न आगच्छति कण्ठात् स्वरः नागच्छति एवं ज्वरभावकेन तत्त्वं ज्वरः इति अग्निः शरीरं दहति तप्तायां कृषिकव्रजे तान्ते कृषिकं नाम इन्द्रियाणि इन्द्रियाणां समुदायः न कार्यं करोति सम्यक् दर्शनं नास्ति सम्यक् श्रवणं नास्ति इत्यादिकं भवति चेत् किं भवति बन्धुजने दूने बन्धुजनाः सर्वे माता पितृ भ्राता इत्यादयः अपि दुःखिते सति कृतप्रलपणे भवान् प्रलापं करोति तत्र ओळरल् इति उच्यते खलु पुनः धैर्यं किं करो धैर्यं विधातुं धैर्यं कर्तुं किं करोति कलितामय प्रशमनात् जात शिरोवेदना उदरवेदना इत्यादि वेदना प्रशमनात् निवारणात् वैद्यात् परं कः शक्तः वर्तते डॉक्टर एव सर्वं जानाति वैद्य एव सर्वं जानाति इति वैद्यस्य प्रशंसां करोति अयं विश्वावसुः विश्व अवगतं वा मस्ते दुस्सहवेदना कबलिते मग्ने स्वरेन्दर्गतं तप्तायां ज्वरपावकेन च तनौ धूने बन्धुजने कृतप्रलपणे धैर्यं विधातुं पुनः कश्शक्तः कलितामय प्रशमनात् वैद्यात् परो विद्यते वैद्यात् परः कः श्रेष्ठः वर्तते अनन्तरं पुनः वदति द्वितीयः श्लोकः न धातु विज्ञानविद्युक्तौ तस्य खण्डनं करोति मा बोधि वैद्यकापि महामयेषु प्राप्तेषु यो विजगति प्रतितस्तमेव अकारयत् किल एव विशेषदर्शी भोगोपितेन विषगेवणदूषणीयः स्वामी भगे पश्यन्तु वैद्यकं महाबोधिः वैद्यकं वैद्यशास्त्रं न जानाति वैद्यशास्त्रं न जानाति इति भवान् न वदतु कुतः इत्युक्ते कापि महामयेषु प्राप्तेषु महामयः इदानीं 2019 मध्ये अस्माकं कोरोना इत्यादिकं जातम्
कार्यकालदत्ता सर्वोऽपि भिषक् वैद्यः श्रूयते वा? किमपि न श्रूयते स्वामी। इदानीं श्रूयते वा? इदानीं इदानीं श्रूयते। प्रथमं कट् जातं तत्र नेट् प्राब्लम् अस्ति यथा। इदानीं पश्यामि, पश्यन्तु वैद्यक्रियागी तावत् सर्वकालमेव ग्रन्थज्ञानेन भवति, नाम पुस्तकं दृष्ट्वा एव भवति न भवति, अपि तु अनुभवज्ञानेनापि भवितुमर्हति, अनुभवज्ञानेनापि भवितुमर्हति। अतः वैद्यः एव सर्वतः श्रेष्ठः इति विश्वावसुः वैद्यं स्तोत्रं करोति। कष्टमको कृत उपकारेषु अगताङ्गारेषु कृतज्ञैव निर्विघ्नो लोकः। सः सर्वानपि रक्षति वैद्यः, परन्तु सर्वेपि लोके किं कुर्वन्ति? कृतज्ञाः वर्तन्ते इति कवयः एवं कथयन्ति। निवृत्ताध्वरकृत्यऋत्विजमतोत्तीर्णापगो नाविकम् युद्धान्ते सुभटञ्च सिद्धविजयो ओढारमप्तस्थलः वृद्धं वारवधूजनं चकितवः निर्दिष्टतद्यौवनं दस्तातङ्गजय चिकित्सकमपि वेष्टिप्रदयार्थिनम्। चत्वारि उदाहरणानि अयं कविः कथयति। किं प्रदेयार्थिनं ऋत्विजं, प्रदेयार्थिनं नाम अध्वरम् इत्युक्ते यागः, यागः समाप्ति अनन्तरं या अध्वरकृतं याग ऋत्विजं दक्षिणादिद्रव्यं पूर्वं यत् दत्तं तद् दान अनन्तरं ऋत्विजं ज्येष्ठी। सर्वे एवमेव कुर्वन्ति खलु। तत्र वयं गृहे तावत् होमादिकं कुर्मः, सुदर्शन होमादिकं कुर्मः, तदानीं तत्र अस्माभिः सहस्ररूप्यकाणि प्रत्येकस्य दीयते इत्युक्तं, परन्तु 500 दत्तं चेत् किं करोति? तत्र यजमानं निन्दति यः आगतवान्। एवं निवृत्ताध्वरकृत्य ऋत्विजमतो अनन्तरं किं करोति? उत्तीर्ण आपगा नदी, नदी तावत् तरिता, तदनन्तरं नाविकं कर्णधारं नाविकं सिद्धविजयः तं निन्दामः। एवं सिद्धविजयो ओडारमप्तस्थलः, युद्धे तावत् यः तावत् पराक्रमरूपेण रथं चालितवान् तेन विजयः प्राप्तः, अनन्तरं तं वीरपुरुषं वयं निन्दामः। एवं आप्तं गन्तव्यस्थानम् ओडारं वाहकं निर्घट्ट असगदुपभोगेन विनाशितं पारस्त्रीजन यौवनं तारुण्यं धूर्ताः वृद्धं वारवधूनां नाम वारस्त्री इति उच्यते, कणिका इति उच्यते। तावत् यदा तेषां पुरुषाणाम् उपभोगाय भवन्ति, यदि तासां वयः जातः चेत् एताः वारस्त्रियः व्यर्थाः इति वदन्ति। एवं त्वस्तातङ्गचयः अस्माकं रोगः इदं पद्यं भवन्तः एकं नोट् किमपि अस्ति चेत् लिखन्तु, अथवा श्वः भवन्तः अवश्यं लिखन्तु, अहं श्वः अवश्यं भवन्तः प्रेषयन्तु इति प्रार्थये। करिष्यामः। न अवगतं स्वामी, किं अध्वरं ये करोति तेषां तावत् विधेयार्ति द्वेष्टि, अनन्तरं नदीतरणानन्तरं नाविकं द्वेष्टि, अनन्तरं विजयप्राप्ति अनन्तरं पटं द्वेष्टि, अनन्तरं पारस्त्रीणामपि वृद्धा जाता इति कारणात् युवानः द्वेषं कुर्वन्ति। एवं व्याधिनिवारणानन्तरं वैद्यान् द्वेषं कुर्वन्ति इति येषां यदा द्वेषं कुर्वन्ति इति अस्मिन् श्लोके वर्णितमस्ति। अत्र एतावत्पर्यन्तं भिषक् वर्णनम् इति कवेः
वर्णं कृतमस्ति अवगतं वा मैडम कमलवल्ली मैडम अवगतं स्वामी मध्ये मध्ये तत्र इंटरनेट प्रॉब्लम अन्यत् किमपि नास्ति इदानीं कविवर्णनं कविः विमानम् अग्रतः चालयन् सोपान कृशानुसखे अत्र पश्य कवीनामेषां शास्त्रैः विप्रतिषिद्धां चर्यां पश्यन्तु तत्र कवीनां चर्याम् आचारं पश्य इति वदति किं श्रीनाथस्तवनानुरूपकवनां वाणीं मनोहारिणीं कष्टं भा कवयः कदर्यकुटिल क्ष्मापालसात्कुर्वते दूरोपाकृतसौरसैन्धवपयो देवाभिषेकोचितं संसेके विनियुज्यते सुमतयः सकालवलस्य किम् तत्र कवीनां विषये अयं श्लोकः किम् इत्युक्ते श्रीनाथस्य श्रीहा कष्टम् अहो कष्टम् इति आरम्भं करोति किं श्रीनाथस्तवनानुरूपकवनां त्वमे भगवतः வாயினால் நமோ நாராயணாவன்னு மற்றை கவியை மற்ற உலகத்தில் உள்ளதை பாட மாட்டேன்னு ஆழ்வார்கள் சொல்றார் அப்படி இருக்கிற இந்த श्रीनाथस्तवनानुरूपं भगवतः स्तोत्रकरणयोपयोग्यता विद्यमानाः कयः मनोकारिणीं वाणिनीं अत्यंत सहृदयजनकरूपां वाणीं कवयः किं कुर्वन्ति कदर्य कुटिलक्ष्मापालसात् कुर्वते वक्रबुद्धिमन्तः क्ष्मापालाः भूमिपालाः राजानः तेषां विषये स्तोत्रं कुर्वन्ति किमर्थं स्तोत्रं कुर्वन्ति यदि तेषां स्तोत्रं कुर्वन्ति चेत् किं भवति देवाभिषेकोचितं देवाभिषेकोचितं देवानां स्तोत्रयोग्यं यद् वर्तते तत् दूरोपाहृतसौरसैन्धवपयः दूरात् शतयोजनप्रदेशात् आनीतं गङ्गायाः सैन्धवं पयः उदकमस्ति तद् सेतुबन्धे अभिषेकोचितं जलं किं कुर्वन्ति सागरस्य आलवालं कुर्वन्ति सागरस्य वृक्षस्य आलवालं जलं एवं रूपेण स्वामी किमपि न अवगतं श्रूयते न उदाहरणम् उपमा कालिदासस्य श्रूयते वा न श्रूयते न श्रूयते साधु न श्रूयते हलो मध्ये मध्ये न श्रूयते स्वामी हलो अद्य